हमें वहां से पूछना आप नहीं पाए राष्ट्रीय राष्ट्रस्य होगा राष्ट्रस्य एकदाया ददातु अत्र ददातु पत्रम् अत्र ददातु गच्छतु तत्र गच्छतु तत्र कार्यं कुर्वन्तु भवन्तः अत्र किं कुर्वन्ति तमे कुत्र अस्ति तमे कुत्र अस्ति तमे किम् अस्ति किं भवति उपासनायाश्च उपासनायाश्च स्वतंत्रताम् आम् बहु शोभनम् स्वतंत्रता कुत्र अस्ति स्वतंत्रता स्वतंत्रताम् स्वतंत्रताम् तत्र धन्यवाद।